पितामहानां कृष्णशर्मणां जमदग्निगोत्राणां रुद्ररूपाणां अयं पिण्डस्वधा नमः सकल महालयश्राद्धे अस्मत् प्रपितामहानां महालिङ्गशर्मणां जमदग्निगोत्राणां आदित्यरूपाणां अयं पिण्डस्वधा नमः अस्मत् सकल महालयश्राद्धे पितृपितामह प्रपितामहानां शुभ्राय कृष्ण महालिङ्गशर्मणां जमदग्निगोत्राणां वासु रुद्र आदित्यरूपाणां अयं पिण्डस्वधा नमः अले मेलण सರಿ ಇನ್ನು ಅಭ್ಯರ್ಥಿ ಆಚರಣೆಗೆ ಓಂ ಸಣ್ಣ ಸಣ್ಣ ಅಸ್ಮತ್ ಮಾತೃಣಾಂ सरस्वती सरस्वतीदानीनां जमदग्निगोत्राणां रुद्ररूपाणां अयं पिण्डस्वधा नमः अस्मत् पितामहीनां लिङ्गपादायीनां जमदग्निगोत्राणां रुद्ररूपाणां अयं पिण्डस्वधा नमः अस्मत् प्रपितामहीनां तिरुमलेश्वरीदानीनां जमदग्निगोत्राणां आदित्यरूपाणां अयं पिण्डस्वधा नमः ಇದರಲ್ಲಿ ಈ ಗೋತ್ರದಲ್ಲಿ ಜಮದಗ್ನಿ ಗೋತ್ರದಲ್ಲಿ पितृज्येष्ठानां महालिङ्गशर्मणां जमदग्निगोत्राणां वासु रुद्र आदित्यरूपाणां अयं पिण्डस्वधा अयं पिण्डस्वधा नमः ಅವರ ಮಗಳಿಂದ तत्पत्नी जमदग्निगोत्राणां वासु रुद्र सरस्वतीदानीनां वासु रुद्र आदित्यरूपाणां अयं पिण्डस्वधा नमः कुमारकस्य कृष्णशर्मणां जमदग्निगोत्राणां वासु रुद्र आदित्यरूपाणां अयं पिण्डस्वधा नमः तत्पत्न्याः देवकीदानीनां जमदग्निगोत्राणां वासु रुद्र आदित्यरूपाणां अयं पिण्डस्वधा नमः द्वितीयकुमारकस्य जमदग्निगोत्राणां महालिङ्गेश्वरशर्मणां वासु रुद्र आदित्यरूपाणां अयं पिण्डस्वधा नमः पत्नी कलावतीदानीनां जमदग्निगोत्राणां वासु रुद्र आदित्यरूपाणां अयं पिण्डस्वधा नमः तृतीयकुमारकस्य वेङ्कटरमणशर्मणां जमदग्निगोत्राणां वासु रुद्र आदित्यरूपाणां अयं पिण्डस्वधा नमः कुमार्याः वेङ्कटेश्वरीदानीनां काश्यपगोत्राणां वासु रुद्र आदित्यरूपाणां अयं ಇಲ್ಲಿ ಮಾಡಿ ಹೆಮ್ಮಕ್ಕಳ ಸಾಕ್ಷಿ ಇಲ್ಲಿ वेङ्कटेश्वरीदानीनां वासु रुद्र आदित्यरूपाणां अयं पिण्डस्वधा नमः ಅವು ಮತ್ತೊಂದು ಗಿರಿಜ आंगीरसगोत्राणां गिरिजादानीनां आंगीरसगोत्राणां वासु रुद्र आदित्यरूपाणां अयं पिण्डस्वधा नमः ಮತ್ತೆ ಅಲ್ಲಿ ಆಯ್ತು ಗೋಪಾಲಕೃಷ್ಣ ಇದು ज्येष्ठानां जमदग्निगोत्राणां गोपालकृष्णशर्मणां वासु रुद्र आदित्यरूपाणां अयं पिण्डस्वधा नमः तिरुमलेश्वरीदानीनां त्रिमलेश्वरीदानीनां वासु रुद्र आदित्यरूपाणां अयं पिण्डस्वधा नमः अंगी भारद्वाजगोत्राणां वसु ईश्वरीदानीनां वसु रुद्रादित्यरूपाणां अयं पिण्डस्वधा नमः
ಮತ್ತೆ ಮಾತೃ ಪಿತಾಮಹಿ ಪ್ರಪಿತಾಮಹೀನಾಂ ಅಪ್ಪ ಅಬ್ಬೆಯ ಪಿತಾಮಹೀನಾಂ भारद्वाजगोत्राणां महालिङ्गशर्मणां भारद्वाजगोत्राणां वसुरुद्र आदित्यरूपाणां अयं पिण्डस्वधा नमः पितामही पितामहानां वेङ्कटरमणशर्मणां भारद्वाजगोत्राणां वसुरुद्रादित्यरूपाणां अयं पिण्डस्वधा नमः पितामहानां परमेश्वरशर्मणां भारद्वाजगोत्राणां वसुरुद्रादित्यरूपाणां अयं पिण्डस्वधा नमः मातृपितामही प्रपितामहीनां गोपीदानीनां भारद्वाजगोत्राणां वासु रुद्रादित्यरूपाणां अयं पिण्डस्वधा नमः अयं पिण्डस्वधा नमः मातृसहोदराणां भारद्वाजगोत्राणां परमेश्वरशर्मणां वासु रुद्र आदित्यरूपाणां अयं पिण्डस्वधा नमः रसगोत्राणां मातॄणां अदितिदानीनां मातॄणां वासु रुद्रादित्यरूपाणां अयं पिण्डस्वधा नमः सकल महालयश्राद्धे श्वशुरस्यात्पत्न्याः शालकस्यात्पत्न्याः सपत्नीकानां वसुरुद्रादित्यरूपाणां अयं पिण्डस्वधा नमः सपत्नीक आचार्यवर्गाणां अयं पिण्डस्वधा नमः सपत्नीक गुरुवर्गाणां अयं पिण्डस्वधा नमः सपत्नीक सखीनां सपत्नीक ज्ञातीनां सपत्नीक अमात्यानां सपत्नीक अन्तेवासीनां समस्त ज्ञाता ज्ञातवितृणां